वायवाया आहि दर्शते मे सोमा अरङ्कृताः तेषां पाहि श्रुधि हवम् वाय उक्थेभिर्जरन्ति त्वामच्छा आजरितारः सुतसोमा अहर्विदाः वायो तव प्रपृञ्चति धेना आजिगाति दाशुषे पुरुचि सोमपीतये इन्द्रवायो इमे सुता उपप्रयोभिरागतम् इन्दवो वामुशन्तिः वायविन्द्रश्च चेतथः सुतानां वाजिनीवसु तावाया आतमुपद्रवत वायविन्द्रश्च सुन्वत आया आतमुपनिष्कृतम् मक्ष्वे इत्थाधिया नरा मित्रं हुवे पूतदक्षं वरुणं च रिषादसं धियं घृताचीं साधन्ता ऋतेन मित्रावरुणावृता वृधावृतस्पृशा क्रतुं बृहन्तमाशाधे कवीनो मित्रावरुणा तु विजाता उरुक्षया दक्षं दधाति अपसम्।